राधे राधे, जय श्री कृष्ण। श्रावण मास का पवित्र महीना चल रहा है। आप सब शिव की आराधना कर रहे हैं, लेकिन क्या आप श्रावण का वह सबसे बड़ा रहस्य जानते हैं जो आपकी बंद किस्मत को रातों रात खोल सकता है? धन, वैभव, प्रेम और आकर्षण के देवता शुक्र भगवान शिव के ही परम शिष्य हैं। जब आपका व्यापार पूरी तरह मर चुका हो, दाम्पत्य जीवन खत्म होने की कगार पर हो और चेहरे का तेज बिल्कुल छिन गया हो, तो समझ लीजिए आपका शुक्र मृत अवस्था में है। और मृत शुक्र को केवल एक ही विद्या जगा सकती है, भगवान शिव की मृत संजीवनी विद्या, जो उन्होंने अपने शिष्य श्री शुक्राचार्य जी को दी थी। आज शुक्रवार के दिन कर्म वेदिका पर मैं आपके लिए लाई हूँ स्वयं शुक्राचार्य द्वारा रचित वह दुर्लभ भार्गव कृत शिव स्तोत्र और संजीवनी महामंत्र। ये यूट्यूब पर आपको कहीं नहीं मिलेगा। आज इस पाठ के श्रवण मात्र से आपके जीवन के जो भी हिस्से मृत हो चुके हैं, चाहे वह आपका रुका हुआ धन हो, आपका प्रेम हो या आपका व्यापार, वह संजीवनी पाकर तुरंत जीवित हो उठेगा। अपनी आंखें बंद करें और श्रावण की इस चमत्कारी ऊर्जा को अपने भीतर उतरने दें। ॐ नमः शिवाय। ॐ ह्रीं श्रीं शुक्राय शिवशिष्याय नमः। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञमपारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां, त्वं दानवानां च पतिः सदैव, त्वं सर्वभूतेषु चर्तचिन्त, त्वं सर्वलोकस्य गतिः परायणः, त्वं यज्ञकर्ता जगद्दन्तकर्ता, त्वं विश्वकर्ता भुवनस्य गोप्ता, त्वं शङ्करः शूलधरो महात्मा, त्वं देवदेवः शिवकृत्तिवासः, त्वमग्रणिः सर्वसुरासुराणां, त्वं कालकालो मृतनाशनश्च, त्वं वैदिः सर्वधरः सुधन्वः, त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च, त्रयीमयो नित्यमनन्तकोटिः, त्रयीतनुस्त्वं शिवविश्वनाथः, त्वं सोमसूर्याग्निविलोचनश्च, त्वं भस्मधूलिक्षुतुराङ्गयिष्टः, त्वं नागहारो भुजगेन्द्रकर्णो, नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं, शिवं प्रशान्तं परमव्ययं तं, उमापतिं लोकगुरुं निधानं, इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञमपारभावं, सर्वभूतेषु चर्त्यचिन्त्य त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता। त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च। त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च। त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलेक्षुतुराङ्गयिष्टः। त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानम् इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञं पारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां त्वं दानवानां च पतिः सदैव। त्वं सर्वभूतेषु चर्त्यचिन्त्य त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता। त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च। त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च। त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलेक्षुतुराङ्गयिष्टः। त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानम्। इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमुपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। त्वं देव देवोऽसि सदा मुनीनां त्वं दानवानां च पतिः सदैव त्वं सर्वभूतेषु चर्तचिन्त्य त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलिक्षुतुराङ्गयिष्टः त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानम् इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमुपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। त्वं देव देवोऽसि सदा मुनीनां त्वं दानवानां च पतिः सदैव त्वं सर्वभूतेषु चर्तचिन्त्य त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलिक्षुतुराङ्गयिष्टः त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानं इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां त्वं दानवानां च पतिः सदैव त्वं सर्वभूतेषु चर्तचिन्त्य त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलिक्षुतुराङ्गयिष्टः त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानं इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां त्वं दानवानां च पतिः सदैव त्वं। त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता। त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च। त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च। त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलिक्षुतुराङ्गयिष्टः। त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानम् इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां त्वं दानवानां च पतिः सदैव। त्वं सर्वभूतेषु चर्तचिन्त त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता। त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च। त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च। त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलिक्षुतुराङ्गयिष्टः। त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानम् इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनीनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञमपारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां, त्वं दानवानां च पतिः सदैव, त्वं सर्वभूतेषु चर्तचिन्त, त्वं सर्वलोकस्य गतिः परायणः, त्वं यज्ञकर्ता जगदन्तकर्ता, त्वं विश्वकर्ता भुवनस्य गोप्ता, त्वं शङ्करः शूलधरो महात्मा, त्वं देवदेवः शिवकृत्तिवासः, त्वमग्रणिः सर्वसुरासुराणां, त्वं कालकालो मृतनाशनश्च, त्वं वैदिः सर्वधरः सुधन्वः, त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च, त्रयीमयो नित्यमनन्तकोटिः, त्रयीतनुस्त्वं शिवविश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च, त्वं भस्मधूलेक्षुतुराङ्गयिष्टः, त्वं नागहारो भुजगेन्द्रकर्णो, नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं, शिवं प्रशान्तं परमव्ययं तं, उमापतिं लोकगुरुं निधानं, इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनीनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं, नमामि सर्वज्ञमपारभावं, नमामि रुद्रं प्रभुमक्षयं तं, नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां, त्वं दानवानां च पतिः सदैव, त्वं सर्वभूतेषु चर्तचिन्त, त्वं सर्वलोकस्य गतिः परायणः, त्वं यज्ञकर्ता जगदन्तकर्ता, त्वं विश्वकर्ता भुवनस्य गोप्ता, त्वं शङ्करः शूलधरो महात्मा, त्वं देवदेवः शिवकृत्तिवासः, त्वमग्रणिः सर्वसुरासुराणां, त्वं कालकालो मृतनाशनश्च, त्वं वैदिः सर्वधरः सुधन्वः, त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च, कश्च त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिव विश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलिक्षुतुराङ्गयिष्टः त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानम् इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। नमामि शम्भुं पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। त्वं देवदेवोऽसि सदा मुनीनां त्वं दानवानां च पतिः सदैव त्वं सर्वभूतेषु चर्तचिन्त्य त्वं सर्वलोकस्य गतिः परायणः। त्वं यज्ञकर्ता जगदन्तकर्ता त्वं विश्वकर्ता भुवनस्य गोप्ता त्वं शङ्करः शूलधरो महात्मा त्वं देवदेवः शिवकृत्तिवासः। त्वमग्रणिः सर्वसुरासुराणां त्वं कालकालो मृतनाशनश्च त्वं वैदिः सर्वधरः सुधन्वः त्वं विश्वनाथो जगतां पतिश्च। त्रिनेत्रधारी त्रिशिखास्त्रधारी त्रिपुण्ड्रधारी त्रिपुरान्तकश्च त्रयीमयो नित्यमनन्तकोटिः त्रयीतनुस्त्वं शिव विश्वनाथः। त्वं सोमसूर्याग्निविलोचनश्च त्वं भस्मधूलिक्षुतुराङ्गयिष्टः त्वं नागहारो भुजगेन्द्रकर्णो नमामि शर्वं शिरसा नमामि। अनादिमाद्यं परमार्थतत्त्वं शिवं प्रशान्तं परमव्ययं तम् उमापतिं लोकगुरुं निधानम् इन्द्रादिनाथं शिरसा नमामि। भवाय चाद्भवाय च शर्वाय च शिवाय च मृतसञ्जीवनिनाथाय शुक्रपूजिताय नमो नमः। ॐ हौं जूं सः मृतसञ्जीवनिनाथाय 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 नमः। ॐ हौं। मृत संजीवनीनाथाय नमः। ॐ हौं जूं सः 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 मृत संजीवनीनाथाय नमः। प्रिय दर्शकों, संजीवनी विद्या की इस नाद ने अब आपके सोए हुए और मृत शुक्र को पूरी तरह जागृत कर दिया है। याद रखिए, कुंडली में जब शुक्र नीच का हो या राहु केतु से पीड़ित हो तो इंसान पाई पाई को मोहताज हो जाता है और रिश्ते टूट जाते हैं। यदि आप भी लंबे समय से ऐसी समस्याओं से जूझ रहे हैं तो एक बार स्क्रीन पर दिख रहे नंबर से कर्म वेदिका पर संपर्क अवश्य कीजिए। अपनी जन्म पत्रिका का सटीक विश्लेषण करवाकर जानिए कि आपके जीवन की संजीवनी किस उपाय में छुपी है। महादेव और देव गुरु शुक्र आप पर अपनी कृपा करें। वीडियो को लाइक करें और कमेंट में पूरे भाव से हर हर महादेव अवश्य लिखें। इसे अधिक से अधिक शेयर करें ताकि उन लोगों के पास भी यह मंत्र, यह ऊर्जा पहुंच सके जिन्हें इसकी बहुत ज़रूरत है। मिलते हैं अगले वीडियो में, तब तक के लिए अपना और अपनों का ख्याल रखिए। राधे राधे, जय श्री कृष्ण।